वेलकम टू ईपीजी पाठशाला। ईपीजी पाठशालायाः कृते हार्दं स्वागतं व्याहरामः। मम नाम जे रामकृष्णः इति तिरुपतिस्थराष्ट्रीयसंस्कृतविद्यापीठस्य व्याकरणविभागे आचार्योऽस्मि। सम्प्रति नवाह्निके महाभाष्ये सप्तमाह्निके स्थानेतरसूत्रप्रत्याख्यानं तथा सूत्र अंगीकारे प्राप्तदोषनिवारणम् इत्यंशम् आश्रित्य मम पाठः प्रचलिष्यति। अस्य पाठस्य मुख्यांशाः भवन्ति प्रत्यात्मवचनञ्च इति वार्तिकस्य अवतरणं तन्निराकरणञ्च। एवं स्थानेन्द्रतमः इति सूत्रप्रत्याख्यानप्रकारः। सूत्र अंगीकारे सति प्राप्तानां त्रयाणां दोषाणां वारणं, रुवर्णस्य गुणवृद्धिविषयिणी शंका तत्समाधानञ्च, एकादेशे दूषणं तन्निराकरणञ्च, ततः अन्ते पाठस्य सारः इत्येते अस्मिन् पाठे मुख्यांशाः भवन्ति। स्लाइड् 4। स्थानेन्द्रतमः इत्यत्र त्रयः पाठाः अस्माभिः स्वीकृताः। तत्र आद्ये पाठे स्थानग्रहणस्य प्रयोजनं, नाम षष्ठीस्थानयोगा इति सूत्रादेव स्थानग्रहणे अनुवर्तमाने सति पुनः अस्मिन् सूत्रे स्थानग्रहणस्य प्रयोजनम्, एवं अन्तरतमः इत्यत्र तमग्रहणस्य प्रयोजनम् इत्यादिकं पूर्वं विचारितं प्रथमे पाठे। ततः द्वितीयस्मिन् पाठे सप्तम्यन्तपाठनिराकरणेन प्रथमान्तपाठस्वीकारः, नाम संहितापाठे स्थानेन्द्रतमे उरण्ड्रपरः इति, स्थानेन्द्रतमः उरण्ड्रपर इति उभयथापि सम्भवो अस्ति सप्तम्यन्तपाठस्य प्रथमान्तपाठस्य च। तत्र सप्तम्यन्तपाठः यदि स्वीक्रियते चेत् तत्र बहूनां दोषाणां सद्भावात् सप्तम्यन्तपाठः निराकृतः, प्रथमान्तपाठः एव स्वीकृतश्च। सम्प्रति तृतीयस्मिन् पाठे स्थानेन्द्रतमः इति सूत्रस्य प्रत्याख्यानं, केचन लौकिकन्यायाश्च अत्र प्रस्तूयन्ते। तत्र प्रत्यात्मवचनञ्च इति वार्तिकमारब्धं भगवता कात्यायनेन वार्तिककृत। कथम् इत्युक्ते प्रत्यात्मवचनञ्च, प्रत्यात्ममिति वक्तव्यं, किं प्रयोजनं, यो यस्यान्तरतमः सः तस्य स्थाने यथा स्यात्, अन्यस्य अन्तरतमः अन्यस्य स्थाने मा भूत् इति वार्तिकाराणां पङ्क्तयः। एतासां पङ्क्तीनाम् आशयः विवरीते। प्रत्यात्ममिति वक्तव्यम् इति। प्रत्यात्मम् इत्यत्र आत्मानम् आत्मानं प्रति इत्यस्मिन्नर्थे अव्ययं विभक्ति समीप समृद्धिवृद्ध्यर्थाभावात्यया सम्प्रति शब्द प्रादुर्भाव पश्चाद्योगपद्य यथा सादृश्य संपत्ति साकल्यान्तवचनेषु इति सूत्रेण अविभाव समासः। अस्मिन् सूत्रे यद्यपि वीप्सा इति पदार्थः नास्ति, किन्तु यथा शब्दस्य चत्वारः अर्थाः योग्यता वीप्सा पदार्थानिवृत्तिः सादृश्यम् इति। अतः यथा शब्दस्य ये चत्वारः अर्थाः सन्ति तेषु अन्यतमः अर्थः वीप्सा, तस्मिन् अर्थे अत्र अविभावसमासः भवति। यद् अविभावसमासः भवति आत्मन् अम् प्रति इति स्थिते अविभावसमासः कृतः। अनन्तरं प्रथमानिर्दिष्टं समासोपसर्जनसूत्रेण प्रति इति अव्ययसुपसर्जनसंज्ञा उपसर्जनं पौर्णिपाते कृते सति इकोनिचिणेणादेशे प्रत्यात्मन् इति जातं। ततः अनश्च अन्नन्तादविभावात् टच् स्यात् इति सूत्रेण टच् प्रत्यये टकारचकारणबन्धलोपे अ, नाम प्रत्यात्मन् अ इति स्थिते नस्तद्धिते नान्तस्य भस्य टेर् लोपस्यादिति अन्नित्यस्य लोपे प्रत्यात्म अप्रत्यात्म। ततः सुप्रत्यये अव्ययादावसुपैति सूत्रेण लुकि प्राप्ते तं बाधित्वा नाव्ये भाव ततोऽन्तो पंचमे सूत्रेण
सुस्थाने अमादेशः विपूर्वसूत्रेण पूर्वरूपे च कृते प्रत्यात्मम् इति सिद्ध्यति। इदानीम् अस्य वार्तिकस्य आशयः कः इत्युक्ते उदाहरणार्थं दैत्य अरिहि इत्यत्र अकारद्वयमस्ति। द्वयोः अकारयोः परस्परं सवर्णसंज्ञा अस्ति। एवं श्रीशः इत्यत्र श्री ईशः अत्रापि द्वयोः इकारयोः परस्परं सवर्णसंज्ञा अस्ति। कथम् इत्युक्ते समानस्थानत्वात् समान आभ्यन्तरप्रयत्नत्वात् च। एतावता किं जातमिदानीं द्वयोः अकारयोः सवर्णसंज्ञा अस्ति परस्परम्, एवं द्वयोः इकारयोरपि परस्परं सवर्णसंज्ञा अस्ति। एतावता इमौ द्वावपि सवर्णसंज्ञकौ इति जातम्। तर्हि उभयत्रापि सावर्ण्यम् इति धर्मः अस्ति इति हेतोः कदाचित् द्वयोः अकारयोः स्थाने ईकारः स्यात्, द्वयोः इकारयोः स्थाने आकारः स्यात्, एवं द्वयोः उकारयोः स्थाने आकारः ईकारो वा स्यात्। कुतः इत्युक्ते आकारोऽपि सवर्णः, ईकारोऽपि सवर्णः, ऊकारोऽपि ऋकारोऽपि, तथा च त्रिष्वपि सावर्णमस्ति इति हेतोः अन्यस्य वर्णस्य स्थाने अन्यः सवर्णसंज्ञकः प्राप्नोति। तद्वारणार्थम् इदं वार्तिकम् आवश्यकम् इति वार्तिकाराणाम् आशयः। एवं स्थिते भगवता भाष्यकृता पतञ्जलिना इदं वार्तिकं निराकृतं। कथम् इति चेत् प्रत्यात्मवचनम् अशिष्यं स्वभावसिद्धत्वात्। प्रत्यात्मवचनम् अशिष्यं किं कारणं? स्वभावसिद्धत्वात्। स्वभावतः एतत् सिद्धं तद्यथा समाजेषु समासेषु समवायेषु च आस्यतामित्युक्ते न च उच्यते प्रत्यात्मम् इति प्रत्यात्मञ्च आसते इति भाष्यकाराणां पङ्क्तयः सन्ति। इदानीम् आसां पङ्क्तीनां विवरणं दीयते। समाजः नाम उत्सवेषु सङ्घातः इत्यर्थः। एवं समासः इत्युक्ते सह भोजनं, समवायः इत्युक्ते कस्याञ्चित् क्रियायां मेलनम् इति। अत्र भाष्यकारैः समाजः, समासः, समवायः इति त्रीणि पदानि प्रयुक्तानि। एकैकस्य पदस्य अयमर्थः जातः। अत्र एतेषु आस्यतां नाम समाजेषु आस्यतां, समासेषु आस्यतां, समवायेषु आस्यताम् इति तत्तत् सन्दर्भानुसारेण कदाचित् केनचित् प्रयुक्तम् इदं वाक्यम्। आस्यतां नाम भागः गृह्यताम् इत्यर्थः। उत्सवेषु भागः गृह्यतां, सहभोजने भागः गृह्यतां, कस्याञ्चित् क्रियायां भागः गृह्यताम् इत्येवं रीत्या प्रेरणा अत्र क्रियते। तदा प्रत्यात्मम् इति नोक्तं स्वस्वसमाजादिष्वेव आसते। नाम यस्य योग्यः इतरः भवति तेनैव सह आस्ते, यस्तु तेन सह आगन्तुं न योग्यः तेन सहायं नायाति। एवमेव यः वर्णः यस्य अन्तरतमः स एव तत्र भवति, अन्यस्य वर्णस्य स्थाने अन्यः वर्णः न भवत्येव इति लोकव्यवहारसिद्धोऽयं व्यवहारः। अतः अनेन लोकन्यायेनैव द्वयोः अकारयोः स्थाने आकारे भवति, न त्वीकारः नापि ऊकारः नापि ऋकारः। एवं द्वयोः इकारयोः स्थाने ईकारे भवति, न तु आकारः नापि ऊकारः इत्येवं रीत्या तत्र निरोधः कर्तुं शक्यते इति हेतोः लोकव्यवहारादेव सिद्धत्वात् प्रत्यात्मवचनञ्च इति वार्तिकम् अनावश्यकमेव इति भाष्यकाराणाम् आशयः। अन्तरतमवचनञ्च अशिष्यं योगश्चाप्ययमशिष्यः कुतः स्वभावसिद्धत्वादेव तद्यथा समाजेषु समासेषु समवायेषु च आस्यतामित्युक्ते नैव कृशाः कृशैः सह आसते न पाण्डवः पाण्डुभिः येषामेव किञ्चित् अर्थकृतम् आन्तर्यं तैरेव सह आसते। तथा
गावः दिवसं चरितवत्यः यः यस्याः प्रसवो भवति तेन सह शेरते तथा यान्येतानि गोयुक्तकानि संघुष्टकानि भवन्ति तानि अन्योन्यम् अपश्यन्ति शब्दं कुर्वन्ति इति। नाम वार्तिकस्य प्रत्याख्यानं यथा कृतं प्रत्यात्मवचनं चेति वार्तिकस्य प्रत्याख्यानं यथा कृतं भगवता पतञ्जलिना तेनैव क्रमेण स्थानेऽन्तर्गतविहित सूत्रस्यापि प्रत्याख्यानं कर्तुं शक्यते इति एताभिः पङ्क्तिभिः प्रोक्तम्। पंक्तीनाम् आशयः इदानीं विवरिष्यते। अन्तरतमवचनञ्च इत्युक्ते सूत्रमपि इत्यर्थः। किमर्थम् एवं रीत्या वक्तव्यम् इत्युक्ते स्थानेन्द्रतमः इति सूत्रे पदद्वयं वर्तते। स्थाने अन्तरतमः इति। कदाचित् केषाञ्चित् भ्रान्तिः स्यात् अन्तरतमः इति यत् पदं वर्तते तस्य प्रत्याख्यानं वा इति न। अंतरतमवचनम् इत्युक्ते अंतरतम इत्येतत् पदघटितं संपूर्णं स्थानेऽन्तरतमः इति सूत्रम् अशिष्यम् इत्युक्ते अनावश्यकम् इत्यर्थः। अत एव भगवता उक्तं योगश्चापि अयम् अशिष्यः इति। योगः इत्युक्ते सूत्रम् इत्यर्थः। कदाचित् केवलम् अन्तरतमं वचनम् इत्युक्ते स्थानेऽन्तरतमसूत्रे अन्तरतमः इति पदस्यैव प्रत्याख्यानमिति चिंतना स्यात्, तथा न। योगः नाम संपूर्णं सूत्रमिदम् अशिष्यम् इति तत्र उक्तम्। कः हेतुः इत्युक्ते पूर्वं यः हेतुः प्रदर्शितः स्वभावसिद्धत्वमेव अत्रापि हेतुः इति। अत्र पूर्वं वार्तिकप्रत्याख्यानवेलायां यद्वाक्यं स्वीकृतं तदेव वाक्यम् अत्र स्वीकृतं, किन्तु किञ्चित् विस्तृततया अत्र प्रोक्तं भगवता पतञ्जलिना। कथं? समाजेषु समासेषु समवायेषु च आस्यताम् इति। पूर्वमुक्तं समासशब्दस्य कः अर्थः, समासशब्दस्य कः अर्थः, समवायशब्दस्य कः अर्थः इति। अत्र गुणप्रमाणकृतसादृश्यपरिहारेण विद्याद्यर्थकृतम् आन्तर्यम् आश्रीयते। यथा अत्र दृष्टान्तः नैव कृशाः कृशैः सह आसते न पाण्डवः पाण्डुभिः इत्युक्तं। नाम समाजेषु समासेषु समवायेषु च आस्यतामित्युक्ते नाम तान् पुरुषान् उद्दिश्य इदं प्रयुक्तं। तदानीं ये कृशाः भवन्ति ते कृशैः सह गच्छन्ति इति नास्ति नियमः। ये च पाण्डुवर्णाः भवन्ति ते पाण्डुवर्णैः सह गच्छन्ति इति न नियमः। अतएव कृशत्वं नाम अत्र प्रमाणं, पाण्डुत्वं नाम गुणः। अतः तद्गुणवन्तः इत्युक्ते कृशत्वरूपं यत् प्रमाणम् एवं पाण्डुत्वरूपं यो गुणः तत्प्रमाणवन्तः अथवा तद्गुणवन्तः ये भवन्ति तैः सह एव ते आसते इति न हि अर्थः। किं तर्हि विद्याद्यर्थकृतमेव आन्तर्यम् आश्चर्यते। लोके इदमस्माभिः अनुभूयते, सुस्पष्टं प्रतिदिनं दृश्यते। नाम समानस्तरः यः भवति पुरुषः तेनैव सह अस्मदादीनां गमनं भवति, तेनैव सह अस्मदादीनाम् आगमनं च भवति इति। यथा कुत्रचित् उक्तं गावश्च गोभिस्तुरगास्तरङ्गैर्मूर्खाश्च मूर्खैः सुधियः सुधीभिः समानशीलौ व्यसनेषु सख्यम् इति। अतः अहं कृशः अस्मि, अतः अन्यः कृशः यः भवति तेन सह अहं गमिष्यामि, अथवा अहं पाण्डुवर्णः अस्मि, अन्यः यः पाण्डुवर्णः तेन सह गमिष्यामि इति न कोऽपि चिन्तयति। किं तर्हि अहं विद्यावान् अस्मि, मम काचित् प्रतिष्ठा वर्तते इति हेतोः केनचित् विद्यावता सह एव गम्यते। एवं धनिनोपि तथैव कुर्वन्ति। यस्तु धनी भवति सः धनिना सहैव गच्छति। कुतः इत्युक्ते आन्तर्यं तादृशं भवति। तत्र अन्यदपि उक्तं भगवता भाष्यकृता न केवलं मनुष्येषु अयं व्यवहारः पश्वादिष्वपि, पश्वादीनां विषयेपि। तत्र दृष्टान्तः यथा गावः प्रतिग्रामम् अथवा प्रतिगृहं प्रातः घासभक्षणार्थं कुत्रचित् बहिः गच्छन्ति। सायं यदा आयान्ति
ప్రాతః గావః చరితవత్యః పునః గృహమాగత్య స్వస్వప్రసవేనైవ శేరతే అన్యస్యాః గోః ప్రసవః భవతి కింటు తేన సహ ఇయం గౌః న శేతే కిం తర్హి స్వస్యాః యః ప్రసవో భవతి తేనైవ సహ శేతే ఇతి అతః న కేవలం మనుష్యేష్వేవ అయం వ్యవహారः కింటు పశుష్వపి వ్యవహారः వర్తతే అతః స్వభావసిద్ధత్వాదేవ అత్ర అభీష్టः అర్థः సిద్ధ్యతి ఇతి హేతోః స్థానేంతరవహిన సూత్రమపి అనావశ్యకమేవ ఇతి భాష్యకారాణాం ఆశయः. అనంతరం అత్ర ఆక్షేపः కృతः భోః భవతా మనుష్యాణాం విషये దృష్టాంతः ఉక్తः పశూనాం విషये దృష్టాంతः ఉక్తः ఏవం తావత్ వ్యవహారः చేతనావత్సు భవతి నతు అచేతనేషు తస్య ఉద్దేశం ఇత్యుక్తే సూత్రాణి తు అచేతనాని ఇత్యర్థः. అతః స శంకతే సత్యం భవదుక్త వ్యవహారः అస్తి కుత్ర చేతనావత్స్వేవా ఇతి. తదనీం భాష్యకారాः వదంతి భోః అయం వ్యవహారः న కేవలం చేతనేషు అచేతనేష్వపి కథం ఇత్యుక్తే లోష్టః క్షిప్తః బాహువేగం గత్వా నైవ తిర్యగ్గచ్చతి న ఊర్ధ్వమారోహతి పృథివీ వికారः పృథివీవేవ గచ్చతి ఆంతర్యతః ఇతి. విలక్షణాः దృష్టాంతాः అత్ర భగవతా పతంజలినా ప్రదర్శితాः. లోష్టः ఇత్యుక్తే పాషాణం ఇది చింతయామः. తత్ర యావతి అస్మాకం శక్తిర్భవతి తావత్యా శక్త్యా ఉపరి యదా వయం క్షిపామः తదానీం బాహువేగం గత్వనం అస్మాకం బాహోః యావతి శక్తిః వర్తతే యావాన్ వేగः వర్తతే తావత్పర్యంతం ఉపరి గత్వా నైవ తిర్యగ్గచ్చతి న ఊర్ధ్వం ఆరోహతి కుతః ఇత్యుక్తే లోష్టः నామ పృథివీ వికారः అస్తి ఇతి హేతోః పృథివీమేవ గచ్చతి న తు ఊర్ధ్వం ఆరోహతి నాపి తిర్యగ్గచ్చతి ఇది ఏకः దృష్టాంతः పృథ్వీ సంబద్ధः దృష్టాంతः. ఏవం తథా యాః ఏతాః ఆంతరిక్ష్యః సూక్ష్మాః ఆపః తాసాం వికారో ధూమః సహ ధూమః ఆకాశే నివాతే నైవ తిర్యగ్గచ్చతి న అర్వాగ్ ఆరోహతి అవ్వికారः అపయేవ గచ్చత్యాంతర్యతః ఇతి. అయమపి విలక్షణः దృష్టాంతः. సముద్రే యాః ఆపః భవంతి యజ్జలం భవతి ఇదమేవ జలం కేనచిత్ ప్రకారేణ మేఘాన్ ప్రతి గచ్చతి. తత్ర మేఘేషు సూక్ష్మరూపతయా ఇమాః ఆపః తిష్టంతి. యాః ఏతాః ఆంతరిక్ష్యః సూక్ష్మాః ఆపః ఇత్యుక్తే సముద్రాత్ అంతరిక్షం గతాః. తాసాం వికారో ధూమః సహ ధూమః ఆకాశే నివాతే సతి నైవ తిర్యగ్గచ్చతి న అర్వాక్ ఆరోహతి అవ్వికారः అపయేవ గచ్చతి ఆంతర్యతః. అపాం వికారः అయం ధూమः ఇది హేతోః పునః జలం ప్రతి ఏవ ఆయాతి ఇతి. తతః తృతీయः దృష్టాంతः జ్యోతిషాం వికారः అర్చిః. అర్చిః నామ కిరణः ఇత్యర్థः. జ్యోతిషాం వికారः అర్చిః ఆకాశదేశే నివాతే సుప్రజ్వలితం నైవ తిర్యగ్గచ్చతి న అర్వాక్ ఆరోహతి జ్యోతిషः వికారः జ్యోతిరేవ గచ్చతి ఆంతర్యతః. సంప్రతి అత్ర జ్యోతిః ఇత్యుక్తే సూర్యः ఇది స్వీకుర్మः. సూర్యస్య వికారः యः అర్చిః ఇత్యుక్తే కిరణः భవతి సः ఆకాశదేశే నివాతే సుప్రజ్వలితం నైవ తిర్యగ్గచ్చతి న అర్వాక్ ఆరోహతి జ్యోతిషः వికారः జ్యోతిరేవ గచ్చతి ఇత్యేవం రీత్యా అత్ర పృథ్వీ దృష్టాంతः ఉక్తः జలదృష్టాంతः ఉక్తः ఏవం తేజసः దృష్టాంతోప్యుక్తः. అతः సాదృశ్యం ఇది వ్యవహారः యः వర్తతే చేతనావత్సు ఇత్యేవ నాస్తి అచేతనేష్వపి అయం వ్యవహారः వర్తతే ఇది హేతోః
एतत् सूत्रं विनापि यः यस्य सदस्यो भवति तेनैव सः गच्छति तेनैव सः तिष्ठति इति हेतोः इदं सूत्रम् अनावश्यकमेव इति भगवता भाष्यकृता प्रत्याख्यातमिदं सूत्रं नम्बर् अनन्तरं सूत्र अंगीकारे केचन दोषाः सन्ति सूत्रं प्रत्याख्यातुं शक्यते नास्ति शङ्का कथम् इत्युक्ते व्यञ्जनस्वरौ व्यतिक्रमे च तत्कालप्रसङ्गः इति व्यञ्जनव्यतिक्रमे स्वरौ व्यतिक्रमे च तत्कालता प्राप्नोति व्यञ्जनव्यतिक्रमे इष्टम् उक्तम् आन्तर्यतः अर्धमात्रिकस्य व्यञ्जनस्य अर्धमात्रिकः इक् प्राप्नोति इति भाष्यकाराणां पङ्क्तयः अत्र व्यञ्जनञ्च स्वरश्च व्यञ्जनस्वरौ व्यञ्जनस्वरयोः व्यतिक्रमः व्यञ्जनस्वरव्यतिक्रमः इति द्वन्द्वगर्भितषष्ठी तत्पुरुषसमासः एवं स्थिते व्यञ्जन स्वर इति अनयोः द्वयोः शब्दयोर्मध्ये स्वर इति शब्दः अल्पाच्कः भवति तथा च अल्पाच्तरम् इति सूत्रानुसारेण स्वरशब्दस्य पूर्णिपाते स्वरव्यञ्जनव्यतिक्रमे इति वक्तव्यमस्ति किन्तु व्यञ्जनस्वरव्यतिक्रमे इति अल्पाच्तरस्यापि स्वरशब्दस्य पूर्णिपातः न कृतः परिणिपातः कृतः किं कारणम् इत्युक्ते अनेनैव ज्ञाप्यते उच्चारणक्रमविवक्षा अपि कदाचित् आश्रीयते नाम अस्माकम् उच्चारणे यः क्रमः वर्तते तं क्रमम् आश्रित्य अल्पाच्तरस्यापि परिणिपातः भवति एवं बहुवचकस्यापि पूर्णिपातः भवति इति अनेन ज्ञायते इति अत्र व्यञ्जनव्यतिक्रमे उदाहरणद्वयमुक्तं कथम् इष्टम् उक्तम् इति कथमत्र प्रक्रिया इत्युक्ते यजदेवपूजासङ्गतिकरणदानेषु इति धातुः तस्मात् धातुः निष्ठा इति सूत्रेण क्तप्रत्ययः यज त व्रश्च भ्रश्च सृज मृज यज राज भ्राज छशांशः इति सूत्रेण जकारस्य स्थाने षकारादेशः यश त इति स्थिते वचिस्वपि यजादीनां किति इति सूत्रेण यकारस्य स्थाने संप्रसारण विकारः भवति संप्रसारणसूत्रेण पररूपे कृते सति इषुता ष्टुनाष्टु इति सूत्रेण ष्टुत्वे कृते इष्टम् इति सुप्रति अमादेशे पूर्वरूपे च इष्टम् अत्र एवमेव उक्तं वपबीजसन्ताने इति धातुः पूर्वोक्तरीत्या निष्ठा तप्रत्ययः वकारस्य स्थाने संप्रसारण वचस्वबीजादीनां किति इत्येव तत्र संप्रसारण उकारः संप्रसारणसूत्रेण पूर्वोक्त उक्तम् इति अत्र यजधातोः स्थाने नाम यकारस्य स्थाने इकारः वपधातोः वकारस्य स्थाने उकारः इदानीं तत्र यकारः व्यञ्जनं द्वर्धमात्रकम् इति यकारः अर्धमात्राकालिकः वकारोऽपि अर्धमात्राकालिक इति हेतोः यकारस्य स्थाने अर्धमात्राकालिकः इकारः प्राप्नोति एवं वकारस्य स्थाने अर्धमात्राकालिकः उकारः प्राप्नोति कुतः स्थानेन्तरतमः प्रसंगे सति सदृशतमः आदेशः स्यात् इत्युक्ते तस्य आदेशस्य अर्धमात्रिकौ एव नाम स्थानिनः अर्धमात्राकालिकत्वात् इकारोकारौ आदेशावपि अर्धमात्रिकौ स्याताम् इति दोषः तत्र दोषस्य वारणं क्रियते नैव लोके नैव वेदे अर्धमात्रिकः इक् अस्ति कस्तर्हि मात्रिकः यो अस्ति स भविष्यति भाष्यकाराः वदन्ति भवदुक्तं सत्यं नाम अर्धमात्राकालिकः इकारः अर्धमात्राकालिकारः प्राप्नोति इति भवदुक्तं सत्यं किन्तु लोके वा वेदे वा कुत्रापि अर्धमात्रिकः इक् नास्ति इति हेतोः तत्र अर्धमात्राकालिकस्य इकः प्रसङ्गे एव नास्ति कस्तर्हि मात्रिक एव अस्ति इति हेतोः इष्टम् उक्तम् इत्यत्र यद्यपि यकार अर्धमात्रिकः स्यान्नाम वकार अर्धमात्राकालिकः स्यान्नाम किन्तु अर्धमात्राकालिकः नास्ति इति हेतोः एकमात्राकालिकः इकार एव भवति
एकमात्राकालिकः उकारे भवति इति हेतोः नायं दोषः इति प्रथमदोषस्य वारणं कृतं। ततः एतावता व्यञ्जनव्यतिक्रमे इत्युक्तं, व्यञ्जनस्य विषये नाम हलः विषये तावत्पर्यन्तम् उक्तम्। इदानीं स्वरव्यतिक्रमे च, अत्र स्वरः इत्युक्ते अच् इत्यर्थः। स्वरव्यतिक्रमे दध्यत्र मध्वत्र कुमार्यत्र ब्रह्मबन्ध्वर्थम् आन्तर्यतः मातृकस्य द्विमातृकस्य इकः मातृकः द्विमातृकः यण् प्राप्नोति। पुनः एतादृशः एव आक्षेपः। दधि अत्र इति वर्तते। इतः पूर्वं किं जातं? हलां स्थाने अचाम् आदेश। इदानीम् अचां स्थाने यदा हलः आदेशः भवन्ति तत्र दधि अत्र मधु अत्र इत्यत्र एकमात्राकालिकः इकारः एकमात्राकालिकः उकारः वर्तते। अतः एकमात्राकालिकस्य इकारस्य स्थाने एकमात्राकालिकस्य उकारस्य च स्थाने एकमात्राकालिकः यकारः इकारस्य स्थाने यकारः एवं उकारस्य स्थाने एकमात्राकालिकः वकारः प्राप्नुयात्। कुतः? स्थानेऽन्तरतमः प्रसंगे सदृशतमादेश इत्युक्तम्। एवं कुमारी अत्र ब्रह्मबन्धु अर्थम् इत्यत्र ईकारः द्विमात्राकालिकः दीर्घत्वात्, ब्रह्मबन्धु इत्यत्र ऊकारः द्विमात्राकालिकः। अतः द्विमात्राकालिकस्य ईकारस्य स्थाने द्विमात्राकालिकः यण् प्राप्नोति। एवं ब्रह्मबन्धु इत्यत्र द्विमात्राकालिकस्य ऊकारस्य स्थाने द्विमात्राकालिकः वकारः प्राप्नोति, यण् प्राप्नोति इति आक्षेपः। तदानीं समाधानं पूर्वोदे उक्तं। नैव लोके नैव मातृकः द्विमात्रिको वा यण् अस्ति। लोके वेदे वा द्विमात्राकालिकः यण्, द्विमात्राकालिकः यण् कुत्र मातृकः यण् वा द्विमात्राकालिकः यण् कुत्रापि नास्ति। कस्तर्हि? अर्धमातृकः यो अस्ति स भविष्यति। ततः दधि इत्यत्र एकमात्राकालिकः इकारे भवतु, कुमारी इत्यत्र द्विमात्राकालिकः इकारः भवतु, अथापि आदेशस्तु यकारः उभयत्र अर्धमात्रक एव भविष्यति। यो अस्ति स भविष्यति। अतः द्वितीयोऽपि दोषः नास्ति। अनन्तरम् अक्षुच अनेकवर्णादेशेषु अक्षुच अनेकवर्णादेशेषु तत्कालता प्राप्नोति। इदम इषु आन्तर्यतः अर्धतृतीयमात्रकस्य इदमः अर्धतृतीयमात्रम् इवर्णं प्राप्नोति। अत्र वस्तुतः दोषप्रदर्शनवेलायाम् एकत्र सुष्ठु ज्ञायते चेत् स एव पन्थाः अन्यत्र सर्वत्र। अतः किञ्चित् जागरूकतया विलोक्यताम्। अक्षुच अनेकवर्णादेशेषु अक्षुच अनेकवर्ण आदेशेषु तत्कालता प्राप्नोति। यथा इदम इष इति। इदम् इति प्रातिपदिकं। पंचम्यास्तसिल् इति सूत्रेण तसिल् प्रत्ययः क्रियते। तसिल् इत्यत्र इकार लकारे ऋण्बन्धलोपे तस्, इदं तस्। इदानीं प्राग्दिशो विभक्तिः इति सूत्रानुसारेण तसिलः विभक्तिसंज्ञा। यदा विभक्तिसंज्ञा वर्तते इदं तस् त्यदादीनाम् अह येषाम् अकारः अन्तादेशस्य विभक्तौ इदम् अकारस्य स्थाने अकारः। अनन्तरम् अधोगणीयसूत्रेण पररूपे कृते सति ईद इति जातम्। इदानीं नाम इदा तस् इति स्थिते इदम इष् इति सूत्रानुसारेण इष् आदेशः प्रवर्तते इति चेत् अर्धतृतीयमात्रस्य इत्युक्ते ईद इत्यत्र इ द अ इति वर्णत्रयम्। तत्र इकारस्य एकमात्र, अकारस्य एकमात्र, दकारस्य अर्धमात्र इति हेतोः अर्धतृतीय नाम तृतीय अर्धमित्युक्ते सार्धद्वयमात्रिकत्वम् अत्र वर्तते। अतः अर्धतृतीयः यः तत्र ईद इति वर्तते तस्य स्थाने इष् आदेशोऽपि अर्धतृतीयः नाम सार्धमात्राद्वयकालिकः आदेशः इत्यादेशः प्राप्नोति इति पुनः आक्षेपः। तदानीम् उच्यते नैष दोषः भाव्यमानेन सवर्णानां ग्रहणं नास्ति। भोः अयम् इष् भवति भाव्यमानः इत्युक्ते विधीयमानः। भाव्यमानः यः यः भवति
तस्य सवर्णकः कुत्रापि न प्रवर्तते भाव्यमानेन सवर्णानां ग्रहणं नास्ति इति परिभाषया अत्र ई द इत्यस्य स्थाने अर्धतृतीयमात्रिकः इ इति प्राप्नोति इति दोषः वारितः। अनन्तरं तृतीयदोषः आविष्कृतः यथा गुणवृद्ध्येज्भावेषु च अत्र आदौ गुणविषये वृद्धिविषये च उच्यते नाम गुणश्च वृद्धिश्च एज्भावश्च गुणवृद्धेज्भावाः तेषु गुणवृद्धेज्भावेषु गुणवृद्धेज्भावेषु च तत्कालता प्राप्नोति। सम्प्रति गुणविषये वृद्धिविषये च उदाहरणानि दीयन्ते अग्रे एज् विषये उदाहरणानि आयास्यन्ति। खट्वा इन्द्रः खट्वेन्द्रः खट्वा उदकं खट्वोदकं खट्वा एषा खट्वेष खट्वा ऊढः खट्वोढः खट्वा एलक खट्वैलक खट्वा ओदनः खट्टोदनः खट्वा इतिकायनः खट्वैतिकायनः खट्वा औपगवः खट्टोपगवः इति। आन्तर्यतः त्रिमात्र चतुर्मात्राणां स्थानिनां त्रिमात्र चतुर्मात्राः आदेशाः प्राप्नुवन्ति। एकैकं पश्यामः। खट्वा इन्द्रः इत्यत्र आकार इकारयोः स्थाने आद्गुणैसूत्रेण यः गुणः एकारः अत्र उभयोरपि आकार इकारयोः त्रिमात्राकालिकत्वात् त्रिमात्राकालिकः एकारः प्राप्नोति। एवं खट्वा उदकम् इत्यत्रापि आकार उकारयोः उभयोः त्रिमात्रिकत्वात् त्रिमात्राकालिकः ओकारः प्राप्नोति। एवं खट्वा ईशा अत्र आकारः अस्ति ईकारः अस्ति आकारः दीर्घ ईकारोपि दीर्घः इति हेतोः उभयोरपि नाम एकैकस्य द्विमात्रिकत्वे आहत्य चतस्रः मात्राः सन्ति इति हेतोः अत्र चतुर्मात्राकालिकः आदेशः। एवं खट्वा ऊढः इत्यत्रापि गुणः चतुर्मात्राकालिकः गुणः प्राप्नोति। एवं खट्वा एलका चतुर्मात्राकालिकत्वं खट्वा ओदनः चतुर्मात्राकालिकत्वं खट्वा ऐतिकायनः खट्वैतिकायनः खट्ट उपगवः अत्र चतुर्मात्रकालिकाः स्थानिनः सन्ति इति हेतोः चतुर्मात्राकालिका एव आदेशाः स्युः। नाम अत्र एकारो वा ओकारो वा ऐकारो वा औकारो वा नाम यः गुणः अस्ति या च वृद्धिर्वर्तते सगुणः सा वृद्धिः कदाचित् त्रिमात्राकालिकः भवितुमर्हति कदाचित् चतुर्मात्राकालिकः भवितुमर्हति। आन्तर्यतः त्रिमात्र चतुर्मात्राणां स्थानिनां स्थाने त्रिमात्र चतुर्मात्रादेशाः प्राप्नुवन्ति। किं कारणं स्थानेन्तरतमः प्रसङ्गे सति सदृशतमादेशः स्यात् इत्युक्तम् इति अयं दोषः आविष्कृतः। अत्रापि पूर्वदेव समाधानं किञ्चित् सूक्ष्मतया विलिखितं। नैष दोषः तपरे गुणवृद्धि। अत्र भोः एकारः ऐकारः ओकारः औकारः नाम एकारः एवं ओकारश्च गुणसंज्ञकौ ऐकारः औकारश्च वृद्धिसंज्ञकौ तत्र अदेङ्गुणः इति सूत्रे तपरकरणं कृतं। तेन किं ज्ञायते इत्युक्ते तत्र तपरस्तत्कालस्य इति सूत्रानुसारेण द्विमात्राकालिके तत्र भवति न तु त्रिमात्राकालिकः नापि चतुर्मात्राकालिकः। कुतः इत्युक्ते अत् एङ् इत्युक्ते तत्र तात् इत्युक्ते तकारात् परम् एकारः अस्ति एवं तकारात् परम् ऐकारः अस्ति इति हेतोः तत्र तपरे गुणवृद्धि तपरत्वात् द्विमात्राकालिके एव प्राप्नोति इति चेत् तत्र प्रश्नः क्रियते ननु च तः परः यस्मात् सोऽयं तत्परः न तस्य उद्देश्यम् इत्युक्ते तपरः इत्यत्र बहुव्रीहि समासः क्रियते। तथा च वृद्धिरादैच् इत्यत्र तः परः यस्मात् इत्युक्ते तः तकारः परः यस्मात् आकारतः द्विमात्राकालिकस्य आकारस्य वृद्धिसंज्ञा भवति। एवम् अदेङ्गुणः इत्यत्र तः परः यस्मात् ह्रस्वकार अतः अकारस्य विषये तपरत्वं वक्तुं शक्यते। अत्र तथा नास्ति किल तकारात् परः एकारः तकार ओकारश्च एवं तकारात् परः ऐकारः ओकारश्च ननु च तः परः यस्मात् सोऽयं तत्परः नेत्याः तादपि परः तपरः। भोः यथा भवद्भिः बहुव्रीहि समासः स्वीक्रियते स च इष्ट एव। एवं तात् परः तपरः इति पंचमी तत्पुरुषोऽपि अत्र स्वीक्रियते। अतः पूर्वोक्ताः दोषाः सर्वेपि वार्यन्ते। नाम द्विमात्राकालिकस्य स्थाने त्रिमात्राकालिकाः चतुर्मात्राकालिकाः प्राप्नुवन्ति दोषः वार्यते।
तदानीम् आक्षेपः यदि तादपि परः तपरः इत्युच्यते रूदोरप् इति सूत्रम्। नाम ऋकारान्तात् उकारान्ताच्च धातोः अप् प्रत्ययः स्यात् भावे अर्थे। यथा यवः स्तवः। इदानीं यु मिश्रणे अमिश्रणे च इति धातुः, स्टै स्तवने इति धातुः। इदानीं रूदोरप् जागृतविलुक्यतां रूदोरप् इत्यत्र ऋत् इत्युक्ते तात् परः तपरः इत्युक्ते तात् परः तपरः ह्रस्वकारः अस्ति। अतः ह्रस्व उकारान्तः धातुः यः अस्ति यु धातुः स्तु धातुः तत्रैव अप् प्रत्ययः स्यात्। लोय् छेदने पोय् पवने इत्यत्र तु दीर्घ उकारान्तौ इमौ द्वौ धातुः स्तः इति हेतोः अत्र तु अप् प्रत्ययः न स्यात्। अतः पंचमी तत्पुरुषस्य स्वीकारे तात्परः तपरे स्वीकारे अयं दोषः अस्ति किल, कथं भवता वार्यते इति आक्षेपः। भोः रूदोरप् इत्यत्र तकारः नास्ति, स्पष्टं रूदोः दकारः एवं वर्तते इति। किं दकारे प्रयोजनं? तकारः अस्ति चेत् तपरस्तत्कालसूत्रेण तत्र तपरत्वं स्वीक्रियते तत्कालस्य ग्रहणम् इति। किं दकारे प्रयोजनम् इति चेत् स पृच्छति किं तकारे इति चेत् यतोहि इदानीं दीर्घे ऊकारान्तेपि अप्रत्ययः इष्टः, ह्रस्वे उकारान्तेपि अप्रत्ययः इष्टः, तर्हि तकारस्य प्रयोजनं किमपि नास्ति। किन्तु असन्देहार्थः यदि रु उ इत्यनयोः सन्धिः क्रियते चेत् नाम यणादेशो वा कोऽपि स्यात्, तथा च सन्देहास्पदमिदं स्यात् उच्चारणम्। अतः सन्देहनिवृत्त्यर्थं तकारः इत्युक्ते तर्हि दकारोऽपि, अथ मुखसुखार्थः तकारः इत्युक्ते दकारोऽपि। एतावत् किं जातम्? अत्र तकारे कुर्ते वा दकारे कुर्तो वा समानं प्रयोजनं। यतः ह्रस्वान्तेऽपि अप् प्रत्ययः इष्टः, दीर्घे उकारान्तेऽपि अप्रत्ययः इष्टः, अतः तदयोः नास्त्येव प्रयोजनम्। एतावता अयं दोषः वारितः गुणभावे वृद्धिभावे च। एज् भावे कुर्वाते आन्तरितः अर्धतृतीयमात्रस्य टिसंज्ञकस्य अर्धतृतीयमात्रः एज् पराप्नोति इति। इदानीम् अत्र कुर्वाते नाम डुक्रीकरणे इति धातुः वर्तमाने लट् प्रथमपुरुषद्विवचने आतां नाम त आतां झ, एवं मध्यमपुरुषद्विवचने त आतां झ तास् आधाम् इति प्रत्ययः। इदानीं ताम् इत्यत्र आम् वर्तते, थाम् इत्यत्रापि आम् वर्तते, अर्धतृतीयमात्रः नाम आकारस्य मात्रा द्वयं, मकारस्य अर्धतृतीयमात्रः। तादृशः एव एकारः नाम टित आत्मनेपदानान्टेरे इति सूत्रेण आम् इत्यस्य स्थाने उभयत्रापि एकारः विहितः। उभयत्रापि इति कुर्वाते। इदानीम् अयम् एकारः कीदृशः प्राप्नोति इत्युक्ते अर्धतृतीयमात्रकस्य आम् इत्यस्य स्थाने अर्धतृतीयमात्रः एकारः प्राप्नोति इति पुनः दोषः। तदानीम् उक्तं नैव लोके न च वेदे अर्धतृतीयमात्रः एज् अस्ति, लोके वा वेदे वा कुत्रापि अर्धतृतीयमात्रः कुत्रापि नास्ति इति हेतोः कुर्वाते इत्यत्र यो दोषः भवता प्रदर्शितः सः दोषः नास्त्येव इति। अनन्तरं रुवर्णस्य गुणवृद्धिविषयिणी शङ्का। रुवर्णस्य गुणवृद्धिप्रसङ्गे सर्वप्रसङ्गः विशेषात्। रुवर्णस्य गुणवृद्धिप्रसङ्गे सर्वप्रसङ्गः सर्वे गुणवृद्धिसंज्ञकाः रुवर्णस्य स्थाने प्राप्नुवन्ति। किं कारणम्? अविशेषात्। न हि कश्चित् विशेषः उपादीयते एवं जातीयः गुणवृद्धिसंज्ञकः रुवर्णस्य स्थाने भवति इति अनुपादीयमाने विशेषे सर्वप्रसङ्गः इति। कोऽर्थः इति चेत् एतावत्पर्यन्तं स्थानेन्द्रसूत्राङ्गीकारे ये दोषाः प्राप्ताः ते च निवारिताः। सम्प्रति अयमपि तादृशः। इदानीं ऋकारः अस्ति, ऋकारस्य स्थाने गुणः कः? यथा कृष्णार्धि इत्यत्र सिद्धान्ते अस्माभिः किं क्रियते? कृष्णवृद्धि इति स्थिते आद्गुणीसूत्रेण गुणः भवति, स च गुणः स्थानसममाश्रित्य अकारो भवति, स च वरुणपदसूत्रानुसारेण रपरो भवति, अर् इति भवति कृष्णार्धिः। एवं ऋकारस्य स्थाने यत्र वृद्धिर्भवति आर् इति भवति इति अस्माकम् अनुभवे वर्तते। यथा आर्जवं ऋजु भावः इत्यस्मिन् अर्थे ऋकारस्य स्थाने वृद्धिर्नाम आकार भवति, स च रपरो भवति आर्जवम्।
इदानीं शङ्का अस्ति ऋकारस्य गुणप्रसङ्गे नाम कृष्णार्धी इत्यत्र ऋकारस्य वृद्धिप्रसङ्गे आर्जवम् इत्यादिषु सर्वप्रसङ्गः इत्युक्ते सर्वे गुणवृद्धिसंज्ञकाः रुवर्णस्य स्थाने प्राप्नुवन्ति। ऋकारस्य स्थाने गुणः इत्युक्ते अकार एकार ओकाराः त्रयोपि प्राप्नुवन्ति। एवं ऋकारस्य स्थाने वृद्धि इत्युक्ते अस्माभिस्तु आकारः क्रियते न, आकारेण साकम् ऐकारोऽप्यायाति औकारोऽप्यायाति। सर्वे गुणवृद्धिसंज्ञकाः गुणः इत्युक्ते न केवलम् अकारः एकार ओकारोऽपि प्राप्नुतः, वृद्धि इत्युक्ते न केवलम् आकारः ऐकारः उकारश्च प्राप्नोति। किं कारणम्? अविशेषात्। न हि कश्चित् विशेष उपादीयते। नाम ऋकारस्य स्थाने गुणः इत्युक्ते अकार एव भवति, ऋकारस्य स्थाने वृद्धि इत्युक्ते आकारे भवति इति नास्ति नियमः। यदा नियमः नास्ति सर्वे गुणसंज्ञकाः वर्णाः प्राप्नुवन्ति, सर्वे वृद्धिसंज्ञकाः वर्णाः प्राप्नुवन्ति इति। एवं जातीयः गुणवृद्धिसंज्ञः वर्णस्य स्थाने भवति इति विशेषः नास्ति तत्र। अनुपादीयमाने विशेषे न विशेषे अनुपादीयमाने सति सर्वेषां गुणसंज्ञकानां सर्वेषां वृद्धिसंज्ञकानां वर्णानां सम्भवोऽस्ति इति पुनः आक्षेपः। तत्र उच्यते न वा रुवर्णस्य स्थाने रपर्प्रसङ्गात् अवर्णस्यान्तर्यं न वा एष दोषः। किं कारणं? रुवर्णस्य स्थाने रपर्प्रसङ्गात् उः स्थाने अण् प्रसज्यमान एव रपरो भवति इत्युच्यते। तत्र रुवर्णस्य आन्तर्यतः रेफवतः रेफवान् अकार एव अन्तर्गतो भवति। भोः, एकारः न ओकारः न गुणः, एवं ऐकारः वृद्धिः न प्रवर्तते, औकारवृद्धिर्न। कुतः इत्युक्ते रुवर्णस्य स्थाने ऋ इति यः वर्तते तस्य स्थाने यः अकारो भवति, उः स्थाने उः नाम ऋकारस्य स्थाने यः अण् प्रसज्यमान एव रपरः भवति इत्युच्यते। एवं नाम प्रसज्यमान इत्युक्ते अकारः आदौ भवति अनन्तरं कदाचित् रेफः आयाति इति न। यदा अकारः प्रविशति तदानीं तत्र स एव भवति। एवं ऋकारस्य वृद्धिः इत्युक्ते आकारः यदा भवति सः प्रसज्यमानेव तत्र वृद्धिः रेफवान् भवति, रेफवतः रेफवान् अकारः एव अन्तर्गतो भवति इत्येवम् अयमपि दोषः वारितः। तदनन्तरम् आक्षेपः सर्वादेशप्रसङ्गस्तु अनेकाल्त्वात् सर्वादेशस्तु गुणवृद्धिसंज्ञकः वर्णस्य प्राप्नोति। किं कारणम्? अनेकाल्त्वात्, अनेकाल्स्य सर्वस्य इति। नाम ऋकारस्य स्थाने गुणः इत्युक्ते अर्, ऋकारस्य स्थाने वृद्धि इत्युक्ते आर् इति भवद्भिः उक्तं, बहुत्र इदमुक्तं। तर्हि अर् इत्युक्ते अनेकाल् भवति, आर् इत्युक्ते अनेकाल् भवति। अतः ऋकारस्य इत्युक्ते तथा च किं स्यात्? ऋकारान्तं यद्वर्तते तस्य सम्पूर्णस्य स्थाने गुणः अर् स्यात्। नाम सर्वं स्थानिनं केवलं ऋकारमिति न, सर्वं स्थानिनम् अपहाय तत्स्थाने अर् स्यात्। एवं सर्वं स्थानिनम् अपहाय तत्स्थाने आर् इति स्यात्। कुतः? तयोः अनेकाल्त्वात्। तथा च अलोन्द्यस्य इति सूत्रस्य वस्तुतः अस्माकं तु अलोन्द्यसूत्रानुसारेण ऋकारस्यैव स्थाने गुणः, ऋकारस्य वृद्धिः इति। किन्तु अत्र अलोन्द्यसूत्रं बाधित्वा अनेकाल्सूत्रानुसारेण अर् इति अनेकाल् आर् इति अनेकाल् सर्वादेशौ स्याताम् इति आक्षेपः। तस्य आक्षेपस्य एवं समाधानं न वा अनेकाल्त्वस्य ददाश्रयत्वात् वर्णादेशस्य अविघातः न वा एष दोषः। किं कारणम्? अनेकाल्त्वस्य तदाश्रयत्वात् यदा अयम् उः स्थाने तदा अयम् अनेकाल्, अनेकाल्त्वस्य तदाश्रयत्वात् वर्णादेशस्य विघातो न भविष्यति। भोः, उपदेशवेलायामेव अयम् अर् इति नोपदिष्टः, आर् इति नोपदिष्टः। गुणः अकारः आयाति, वृद्धि आकारः आयाति इत्युक्तम्। अनेकाल्त्वं कथम् आगतम्? अकारम् आश्रित्य अयं रेफः, आकारम् आश्रित्य अयं रेफः, इकारम् आश्रित्य रेफः, ईकार इत्येवं रीत्या यदा अयं ऋकारः उः स्थाने अकारः उः स्थाने प्रवर्तते तदानीम् अयम् अनेकाल्। अतः अनेकाल्त्वस्य तदाश्रयत्वात् नाम यः आदेशः प्रवृत्तः तदाश्रयः भवति, न तु अर्थत्वेन उपदिष्टः नापि आर्त्वेन उपदिष्टः इति हेतोः रुवर्णादेशस्य विघातः न भविष्यति। एतावता अनेकाल्तः स्वरादेशे इति दोषः नास्ति एव इति एकं समाधानम्। अन्यसमाधानम्
अनान्तर्यमेव एतयोरान्तर्यम् एकस्य अन्यतरमा प्रकृतिर्नास्ति अपरस्यापि अन्यतरमः आदेशो नास्ति एतदेव एतयोरान्तर्यम् अनन्तरं वदति भवदुक्तः प्रश्नः अतीव साधुः कुतः इत्युक्ते ऋकारस्य योग्यः आदेशः नास्ति अर् इत्यस्य आर् इत्यस्य योग्यः स्थानी नास्ति ततः अनान्तर्यमेव आन्तर्यं नाम सादृश्यम् असादृश्यमेव एतयोर्द्वयोः सादृश्यम् एकस्य अन्यतरतमा प्रकृतिः नास्ति नाम अर् इत्यस्य सदृशतमा प्रकृतिः नास्ति अपरस्य रु इत्यस्य तरतमः आदेशः नास्ति अतः अत्र अनान्तर्यमेव एतयोः आन्तर्यम् अत्र भाष्यकारणम् अयमाशयः अस्माभिः पूर्वतनेषु पाठेषु यत्र अनेकविधम् आन्तर्यं तत्र स्थानतः अन्तरं बलीयः इत्यत्र अनेकविधम् आन्तर्यं नाम स्थानकृतम् आन्तर्यम् अर्थकृतम् आन्तर्यं गुणकृतम् आन्तर्यं प्रमाणकृत आन्तर्यम् इति चतुर्विधम् उक्तं तावदेव न प्रकारान्तरेण आन्तर्यं वर्तते किं तत् प्रकारेण आन्तर्यं नाम अनान्तर्यमेव आन्तर्यं मातृकस्य रुवर्णस्य मातृकः अकारः गुणः इति तु न दीर्घस्य तुल्यप्रमाणत्वात् एकार ओकारो इत्यपि न किं तर्हि स्थानकृतम् आन्तर्यं केनापि नास्ति इति हेतोः नाम पूर्वमुक्तम् अकारस्य ऋकारेण सह अर् इत्यस्य ऋकारस्य आर् इत्यस्य नास्ति इति हेतोः स्थानकृतम् आन्तर्यं केनापि नास्ति इति हेतोः अनान्तर्यमेव एतयोः परस्परम् आन्तर्यम् अतः एतादृशम् आन्तर्यमाश्रित्य अयम् आदेशः प्रवर्तित न दोषः अत्र पुनः तृतीयं समाधानं संप्रयोगो वा नष्टाश्वदग्धरथवत् अथवा नष्टाश्वदग्धरथ सह संप्रयोगो भवति तद्यथा तवाश्वो नष्टः ममापि रथो दग्धः उभौ संप्रयुज्यावहि इति एवं यवापि तवाप्यन्तरतमा प्रकृतिर्नास्ति ममाप्यन्तरतमः आदेशो नास्ति अस्तु नव संप्रयोगः इति नाम अत्र द्वयोः गमनम् आसीत् रथेन एकस्तु स्वीयेन रथेन गच्छति अपरोपि स्वीयेन रथेन गच्छन् आसीत् कदाचित् गमनवेलायाम् एकस्य पुरुषस्य रथिकस्य अश्वस्य केनचित् कारणेन मरणं जातम् अन्यस्य पुरुषस्य रथस्य दाहः जातः इदानीं किं कर्तव्यम् इत्युक्ते उभयोर्मध्ये तत्र एवं सम्भाषणं भवति तव अश्वः नष्टः ममापि रथः दग्धः अतः उभौ संप्रयुज्यावहि नाम मम रथः भवति तव अश्वः भवति अनेन उभयोः गमनं भविष्यति एवम् इहापि रु अर् इमौ द्वौ एवम् आलोचेतः तवापि अन्तरतमा प्रकृतिर्नास्ति ममापि अन्तरतमः आदेशो नास्ति तदेव आवयोः आन्तर्यम् इति अतः अस्माकं सहगमनं भवतु इत्येवं रीत्या आलोचनं भवति इति अत्र नष्टाश्वदग्धरथवतु इत्यत्र नष्टः अश्वः यस्य सः नष्टाश्वः दग्धः रथः यस्य सः दग्धरथः नष्टाश्वश्च दग्धरथश्च नष्टाश्वदग्धरथौ नष्टादग्धरथौ इव नष्टाश्वदग्धरथवत् इति बहुव्रीहि द्वयगर्भित द्वन्द्वगर्भित तद्धितवृत्तिः अत्र अनन्तरम् एकादेशे दूषणम् एजवर्णयोरादेशे अवर्णं स्थानवर्णप्रधानत्वात् एजवर्णयोरादेशे अवर्णं प्राप्नोति खट्वैलका औपगवः मालौपगवः किं कारणं स्थानिनः वर्णप्रधानत्वात् स्थानी ह्यत्र वर्णप्रधानः इति नाम खट्वा एलका माला औपगवः इत्यत्र इति वर्तते आकारः अस्ति एकारः अस्ति आकारः अस्ति औकारः अस्ति अस्माभिः किं क्रियते उभयोः स्थाने यथासङ्ख्यम् ऐकारः एकत्रादेशः औकारः आदेशः क्रियते न तथा किन्तु स्थानिनः वर्णप्रधानत्वात् अवर्णैव तत्र प्राप्नुयात् इत्याक्षेपः समाधानं चते सिद्धन्तु उभयान्तर्यात् सिद्धमेतत् कथम् उभयान्तर्यात् उभयोः यः अन्तरतमः तेन भवितव्यं न च अवर्णम् उभयोः अन्तरतमम् अवर्ण उभयोः अन्तरतमं नास्ति किं तर्हि ऐकारः अन्तरतमः भवति औकारः अन्तरतमः भवति हेतोः तयोः प्रवृत्तिर्भवति इति एकादेशविषये अयं दोषः नास्ति एतावता अस्मिन् पाठे आदौ प्रस्तावना उपोद्घातः प्रत्यात्मवचनं च इति वार्तिकस्य निराकरणं सूत्रप्रत्याख्यानप्रकारः तदवसरे लौकिकविज्ञानशास्त्रसम्बद्धाः केचन दृष्टान्ताः सूत्राङ्गीकारे प्राप्तानां त्रयाणां दोषाणां निवारणं तपरस्तत्कालस्य सूत्रप्रस्तावना रुवर्णस्य गुणवृद्धिविषयिणी शङ्का तन्निराकरणं तदवसरे
नष्टाश्वदग्धरधन्यायस्य चर्चा ततः एकादेशविषयिणी शंका तत्समाधानम् इत्याद्यंशाः अत्र विस्तरेण विचारिताः इति शम्।